श्रीमद् वाल्मीकि रामायणं सुंदरकांडं अष्टषष्टितमः सर्गः। हनुमता रामार्थं सीताकृत वानर कर्तृक समुद्र तरण चिन्तोद्भावनस्य स्वकृत तत्परिहारस्य च कथनम्। अताहमुत्तरं देव्या पुनरुक्तस्य संभ्रमं तव स्नेहान्नर व्याघ्र सौहार्दादनुमान् यच्च एवं बहुविधं च वाच्यो रामो दाशरथिस्त्वया यथा मां प्राप्नुयात् शीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीर वसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यति गमिष्यसि मम चाप्यल्य भाग्याय सन्निध्या तव वानर अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणम् गते हि त्वयि विक्रांत पुनरागमनाय वै प्राणानमपि सन्देहो मम स्यान्नात्र संशयः तवा दर्शनजं चापि भयं मां परितापयेत् दुःखदुःखतरा दुःखपराभूतां दुर्गतां दुःखभागिनीं दुःखदुःखपराभूतां दुर्गतां दुःखभागिनीं अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहांस्त्व सहायेन हर्युक्षेषु असंशयः कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्युक्षसैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानां सागरस्येह लङ्घने शक्ति स्याद्वैनते यस्य वायोर्वातव वान चानघ ततस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यति समाधानं ब्रूहि वाक्यविदाम्बर काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः बलै समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वपुरीं रामो नयेत्तत् तत्स्याद् दशस्करम् यशस्करं विजयी स्वपुरीं रामो नयेत्तस्यात् यशस्करं यताहं तस्य वीरस्य वनानुपधिना हृता रक्षसा तद्भयादेव तथा नार्हति राघवः बलैस्तु संकुलां कृत्वा लंकां परबलार्दनः मां नयेद्यति काकुस्तस्तत्तस्य सदृशं भवेत् तद्यता तस्य विक्रांतं अनुरूपं महात्मनः भवत्याह शूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं प्रश्रितं हेतु संहितं निशाम्याहं ततशेषं वाक्यमुत्तरमब्रवीत् देवी हर्युक्षसैन्यानामीश्वरः प्लवताम्बरः सुग्रीवसत्त्वसम्पन्नस्त त्वदर्थे कृतनिश्चयः तस्य विक्रमसम्पन्ना सत्त्ववन्तो महाबलाः मनःसङ्कल्पसदृशा निदेशे हरयस्थिताः येषां नोपरि नादस्तान्न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महस्त्वमित तेजसः असकृतैर्महाभागैर्वानरैर्बलसंयुतैः प्रदक्षिणीकृता भामिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तम प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते
प्रेष्यन्ते हीतरे जनाः तदलं परिपाते परितापेन देवी मन्युरपैतुते तदलं परितापेन देवी मन्युरते मन्युरपैतुते एकोत्पातेन तेलं काम एष्यन्ति हरियूतपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिघ्नं सिंहसंकाशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्मन्तं लङ्कादारमुपागतम् नखदं श्रायुधान् वीरान् सिंहर्षार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानां न चिरात् श्रोष्यसे स्वनम् निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् ततो मया वाग्भिरदीनभाषिणी शिवाभिरिष्टाभिराभिप्रसादिता उवाह शान्तिं मम मैथिलात्मजा तवातिशोकेन तथातिपीडिता ततो मया वाग्भिरदीनभाषिणी शिवाभिरिष्टाभिरभि प्रसादिता उवाह शान्तिं मम मैथिलात्मजा तवातिशोकेन तथातिपीडिता इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः।